पठामि संस्कृतं नित्यं वदामि संस्कृतं सदा ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतमातरं वन्दे संस्कृतमातरं वन्दे संस्कृतमातरम्। नमः हरिः ओम्। वागर्धाविव सम्पृक्तौ वागर्धप्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ वन्दे पार्वती परमेश्वरौ। ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्ति शान्ति शान्तिः अस्तु। धन्यवादः। ध्येयमन्त्रं कृपया गायन्तु। अहं पठामि महोदय। पठन्तु महोदय। गायनं पठामि संस्कृतं नित्यं वदामि संस्कृतं सदा ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतमातरम् संस्कृतस्य प्रसाराय नैजं सर्वं ददाम्यहम् संस्कृतस्य सदा भक्तो वन्दे संस्कृतमातरम् संस्कृतस्य कृते जीवन् संस्कृतस्य कृते यजन् आत्मानमाहुतं मन्ये वन्दे संस्कृतमातरम् वन्दे संस्कृतमातरम्। धन्यवादः महोदय। संस्कृतमातरम्। अस्तु। धन्यवादः महोदय। पद्मावती महोदय, इदानीं भवती कुत्र अस्ति? भारतदेशे वा विदेशे? हैदराबाद न महोदय, हैदराबाद नगरे वसामि। आम्, अस्तु। विदेशप्रयाणं नास्ति वा? इदानीं मम पुत्री गर्भवती अस्ति महोदय, इति कारणेन अहम् अस्तु। हैदराबाद नगरे कुत्र अस्ति महोदय? सनत् नगर मध्ये वसामि महोदय। अत्रैव समीपे? अस्तु। सनत् नगर, हाँ महोदय। अस्तु अस्तु, समीपे एव। हाँ महोदय। आगमिष्यन्ति यदा कदापि मम गृहम्। अवश्यं महोदय। मम गृहं जानाति खलु? जून् द्वितीयदिने सीमन्तम् अस्ति महोदय। तद्दिने भवान् आगच्छति इति कारणेन अहं बहु सन्तोषेण पृच्छामि महोदय। प्रणमामि। దయచేసి ఏమి తీసుకురావద్దు, ఎందుకంటే ఈ కాలనీ నిండా దయచేసి ఏమి తీసుకురావు. మీరు అట్లాగే అది కూడా వీలు చేసుకునే నో ప్రాబ్లం. శ్రీ విద్యనాథ
శ్రీవిద్య నాతో కూడా తర్వాత మాట్లాడింది. పర్వాలేదు. అంటే నేను ఖాళీయే కదా, ఒకసారి మీతో కూర్చుందాంలే అనుకున్నాను అంతేను. కాబట్టి వస్తా. అంటే కళ్యాణ్ ఎట్లాగా రాలేదు. కళ్యాణ్ కొంచెం బ్యాక్ పెయిన్ కొంచెం ఎక్కువగా ఉంది తనకి. తనకేదో ఫిజియోథెరపీ. न श्रूयते महोदय, मम एव समस्या वा? स्थितः अस्मि। दूरवाणीं कृतवान् खलु, अतः म्यूट् मध्ये स्थितः अस्मि। अस्तु। सर्वेभ्यः नमस्कारः। महोदय वीडियो स्थापयतु कृपया। पद्मावती महोदय अपि, ज्वालादेवी महोदय अपि कृपया वीडियो स्थापयति चेत् किञ्चित्, अत्र तु अधिकाः जनाः न सन्ति एव, किन्तु नमस्कारः। मुखदर्शनं भवति, किञ्चित् ज्ञानमपि भवति। राज्यलक्ष्मी इति का, पद्मावती महोदय इति का इति। अस्तु। आञ्जनेयल् महोदय नमस्कारः। नमस्कारः महोदय। कल्याणी सुप्रभातं। सुप्रभातं वा सुमध्याह्नं वा? शुभोदयः। न अत्र कल्याणी। कल्याणी महोदय। सायङ्काले एव तावत्। सायङ्कालं नास्ति। मध्या अपराह्नं वा? आद्य समयः 8:00 अस्ति। इदानीं समयः। इदानीं समयः 8:00 अस्ति महोदय। 8:00 प्रातःकाले। प्रातःकाले। अस्तु अस्तु अस्तु, उत्तमम्। पद्मावती महोदय, भवती सनत्नगर् मध्ये निवसति वा? आं महोदय। व्यस्ता अस्ति वा, व्यग्रा अस्ति वा? किञ्चित् समयं दातुं शक्नोति वा पाठनार्थं? मम पुत्री आगामि सप्ताहे गृहम् आगच्छति महोदय। आम् आम् आम्, अस्तु। इति कारणेन अहं समयं न ददामि। आम् आम्, शक्नोमि। गृहिणी भारम्। आं महोदय। अस्तु, उत्तमम् उत्तमम्। अस्तु, वदन्तु किमपि विषयं स्वीकृत्य। कल्याणी महोदय, फिन्लाण्ड् कथमस्ति? भवत्याः नगरस्य नाम किम्? ओलु महोदय। ओलु। ओलु ओलु। ओलु ओलु इति तेलुगु माध्यमे अस्ति, जानाति वा? न जानामि। ओलु इति एवरु। ओ। अनन्तरं एवरु, एवलु, ओलु इति अभवत्। ओ। मम ओलु। स्लाङ्ग् इति। प्रारम्भं तु एवरु इति, तदनन्तरं एवळु तमिळ् कारणात्। एवळ् इति तमिळ् माध्यमे अस्ति खलु, एवळु, तदनन्तरं एलु, ओलु। when they play with the children, क्षम्यतां, बालानां प्रति यदा वयं खेलनं कुर्मः खलु, तस्मिन् समये वदन्ति
ఓలు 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 ఓలొచ్చాలిరా ఓలొచ్చారు आम् महोदय अपि वदति आम् ओलु ओलु इति आम् ओलु आम् नगरम् महोदय अस्तु अद्य अहं फिन्लाण्ड् जीवनशैली सम्बन्धविषयं वक्तुम् इच्छामि वदन्तु उत्तमम् म्, वयं सर्वे अपि ज्ञातुमिच्छन्ति उत्सुकाः महोदय उत्सुकाः उत्सुकाः सन्ति उत्साहमस्ति ज्ञातुम् आं महोदय फिन्लाण्ड् देशे यूरोप् खण्डं खण्डं उपरि अस्ति फिन्लाण्ड् देश राजधानी हेल्सिङ्कि अस्ति फिन्लाण्ड् देश जनसङ्ख्याः 5 अयुतम् अस्ति 5 नियुतम् अस्ति फिन्लाण्ड् देशमपि देशस्य जनसङ्ख्या 5 नियुतम् अस्ति अत्र फिन्लाण्ड् देशमपि शाङ्गन् खलु शाङ्गन् देशं नास्ति वा शाङ्गन् इत्युक्ते यूरोप् खण्डे अस्ति महोदय धनं किम् अस्ति यूरो खलु यूरो धनं यूरो अस्ति साङ्गी समूहे शाङ्घन् इति वदन्ति इत्युक्ते यूरो आम् फिन्लाण्ड् स्काण्डिनेवियन् कण्ट्री इति सर्वेभ्यो वदति एक इस्कान् भक्तमहोदय उक्तवान् स्काण्डिनेविया नास्ति स्कन्द इति स्कन्द अस्ति एक इस्कान् भक्त महोदय उक्तवान् परशुराम परशुराम अत्र आगच्छन्तु तत् कारणे सर्वे फिन्लाण्ड् जनाः भारतीय अस्ति उक्तवान् तत् महोदय इस्कान् भक्त महोदय उक्तवान् फिन्लाण्ड् जनाः परशुराम अंशु अस्ति फिन्लाण्ड् रष्या फिन्लाण्ड् बहु युद्धाः अभवत् 1939 वर्षः बहु युद्धम् अभवत् फिन्लाण्ड् रष्या मध्ये वर्ष आरभ्य आम् महोदय बहु युद्धम् अभवत् परन्तु आनन्दकरविषयं किमपि आनन्दविषयम् अस्ति फिन्लाण्ड् अधुना प्रत्येकदेशम् अस्ति रष्या न मिलति सर्वेभ्यो सैनिक ट्रेनिंग प्राप्नुवन्तः शिक्षणं प्राप्नुवन्तः फिन्लाण्ड् देशं सर्वाधिक सुखिना जनं सन्ति इति उक्तवान् सर्वे इति उक्तवान् किमर्थं फिन्लाण्ड् सुखिना देशः अस्ति अहम् इति चिन्तयति अत्र जनानि सर्वेभ्यो बहु समय बहिः धावनं कुर्मः चलनं करोति धावनं करोति प्रकृति समीपे बहु समयं निवसति फिन्लाण्ड् कार्यालये कार्यं सायंकालं 4 अनन्तरं नास्ति मीटिंग्स् नास्ति मीटिंग्स् नास्ति कार्यं नास्ति 4 अनन्तरं यदि अहम् एकं मेल् प्रेषयति चेत् अहं वार्निंग् प्राप्नोमि
आगामिदिने प्रातःकाले 8:00 प्रेषयतु कृपया। सायङ्कालं 4:00 पर्यन्तं कार्यं न करोति। बहु समयं प्राप्नोति। मम कुटुम्बं सह समयं यापयन्ति। व्यापयन्ति, बहु समयं प्राप्नुवति। फिन्लाण्ड् देशे कार्यालये वेतनं USA UK दृशि नास्ति, बहु नास्ति। भारतदेश वेतनम् अपि अस्ति। मम मित्राणि सर्वे पृच्छन्ति अहं फिन्लाण्ड् आगच्छन्तु वा। अहम् उक्तवती यदि मनस्शान्ति प्रशान्तजीवनम् अस्ति चेत् आगच्छन्तु। आवश्यकं धनं चेत् आवश्यकं चेत् आगच्छन्तु, धनम् अस्ति चेत् न आगच्छन्तु। बहु ट्याक्स् अस्ति, 35% ट्याक्स् अस्ति फिन्लाण्ड् देशे। समयं महोदय भारतदेशे अपि अस्ति एवमेव अस्ति। आं महोदय, भारतदेशे 30 अस्ति, अत्र तु 30%, इतोपि अधिकः। सो फिन्लाण्ड् देशे प्रोग्रेसिव् ट्याक्स् वदति महोदय। प्रोग्रेसिव् ट्याक्स् उक्तवान्, प्रोग्रेसिव् ट्याक्स् भारतदेशे अपि प्रोग्रेसिव् ट्याक्स् एव। प्रोग्रेसिव् इत्युक्ते प्रोग्रेसिव् इति प्रथम 1 यूरो तु अन्त्य रूपाय प्रट्याक्स् चलति। भारतदेशे न 10 लक्षं अत्यन्त भेदमस्ति महोदय। यदि कोऽपि सर्वे करं ददाति, तत्र। आं महोदय। और जीवन भृति कास्ट् अपि किञ्चित् जास्ति अस्ति अत्र। अधिकम् अस्ति महोदय। परन्तु अहम् अत्र सुन्दर प्रकृति, प्रशान्त जीवनशैली मम बहु अत्यन्त रोचति स्म। इत्युक्ते अहं निवसामि, प्रथमं च अहं चिन्तयति 2 वर्षे निवसामि। परन्तु अत्र आगच्छन्तु पर्यन्तम् अहं रोचति स्म। न जानामि, प्रवासजीवनशैली एव। अग्रिमवासरे गमिष्यामः, अग्रिमवासरे न गमिष्यामः। महोदय, आं प्रवासजीवनशैली अस्ति। अहं चिन्तयति फिन्लाण्ड् देशे आगच्छन्तु पर्यन्तम् अहं समयं प्राप्नुवन्ति। भगवद्गीता पठनं करोतु, ललितसहस्रनामं पठनं करोतु। अहम् अधिक स्पिरिचुवल् अहं प्राप्नुवन्ति, आध्यात्मिक जीवनं प्राप्नुवन्ति। इत्युक्ते अहं चिन्तयति भारतदेशे न अहं कृतवान्, कोऽपि भारतदेशम् अहं कृतवती। न जानामि किमर्थं समयं न अहं न जानामि किञ्चित्। परन्तु प्रकृति सुन्दरम् अस्ति। यदि अहं धावनं कृत्वा इच्छामि चेत् रात्रिकाले 10 वादनमस्ति, अहम् एकं एकाकी गच्छन्तु। एव सुरक्षितम् अस्ति। सुरक्षितम् अस्ति। मार्च् मासं प्रतिदिने सूर्यरश्मि समयं 3 निमिषम् अवरोहणम् अभवत् प्रतिदिने। डिसेम्बर् मासपर्यन्तं डिसेम्बर् मासतः जून् पर्यन्तं प्रतिदिने 3 निमिषः
सूर्यरश्मि वर्धते। अवरोहणम् अस्ति जून् पर्यन्तं आरोहणम् अस्ति जून् पर्यन्तम् अवरोहणम् अस्ति इत्युक्ते जून् मासे अहं रात्रिसमये त्रीणि घण्टा अधिकं सूर्य त्रीणि घण्टा अधिकं नास्ति 3 घण्टा रात्रिसमये अस्ति जून् मासे डिसेम्बर् मासे 3 घण्टा सूर्यरश्मि अस्ति एवं वा आं महोदय त्रयात्मक समीपे खलु ध्रुवप्रान्त समीपे खलु भेदः अतीव अस्ति घण्टात्रयात्मक रात्रिसमयः रात्रिसमयः घण्टात्रयमेव नार्दर्न् घण्टात्रयम् नार्दर्न् लैट्स् अपि अहं पश्यामि एवं वा नार्दर्न् लैट्स् सम्यक् रूपेण नास्ति सम्यक् रूपेण दृष्टवान् चेत् अपि उपरि వెళ్ళాలి पर्वतं गन्तव्यं किञ्चित् एकदिनम् एप्रिल् एकदिनं मार्च् एकदिनं नार्थर्न् लैट्स् पश्यामि नार्थर्न् लैट्स् पश्यामि डिसेम्बर् मासे पश्यामि नार्थर्न् लैट् इत्युक्ते वलयाकारं नास्ति आकाशं वर्ण अपि अस्ति महोदय आकाशं ग्रीन् वर्णं रेड् वर्णं अरोरा बोरियस् केनडा देशमपि अस्ति महोदय नार्थर्न् लैट्स् सूर्यरश्मि तस्मिन् समये किञ्चित् रेडियेशन् ट्रान्सिशन् अभवत् महोदय मैग्नेटिक् फील्ड् अयस्कान्तक्षेत्रस्य कारणात् विभिन्न विभिन्नवर्णानि पश्यामि आकाशं नार्थर्न् लैट्स् अत्यन्त खगोल पठनं करोति वा न महोदय खगोल पठनं समीचीनं भवति अत्र खगोल मध्ये एका सरलरेखा अस्ति अत्र ध्रुवनक्षत्रतः सप्तर्षिमण्डलम् अस्ति खलु सप्तर्षिमण्डलस्य अधोस्थित नक्षत्रद्वयं उपयोगं कृत्वा रेखां लिखामः चेत् सरलरेखा भवति प्रयत्नं करोतु अहं तु जानामि अत्र सरलरेखा इत्युक्ते सम्पूर्णखगोलम् उपरि वयं पश्यामः अधः अपि खगोलमस्ति खलु सम्पूर्णवृत्ताकार सरलरेखा भवति अत्र अस्माकं 12 जोडैक् सैन्स् अस्ति सैन्स् अपि वयं द्रष्टुं शक्नुमः अहं जानामि अहं तु दर्शयितुं शक्नोमि यदा अहं फिन्लाण्ड् देशम् आगमिष्यामि तदा दर्शयिष्यामि एवमेव मिल्की स्कै जानाति खलु आं महोदय मिल्की स्कै इति अस्ति अत्र अस्माकं खगोलमस्ति यत् वयं द्रष्टुं शक्नुमः मिल्की स्कै मध्ये तु शताधिकसहस्राधिक खगोलानि सन्ति एतत्तु मेघाः तादृशाः सन्ति तत्र मिल्की स्कै इति एवमपि अत्यन्त उत्तमविषयमस्ति अत्र किं भवति आवत्सरम् entire year you have to observe the sky आवत्सरं दर्शनीयं तदनन्तरम् एकमेकं कृत्वा गोलं खलु एवं गच्छति ध्रुवः तु स्थिरः एव ध्रुवनक्षत्रं तु स्थिरः एव तदनन्तरं entire sky will rotate actually like your moon rise and moon
sunset, moon set and moon goes down, no, same thing, stars also go down actually. अत्युत्तमम् अस्ति। एतत् दर्शनीयं भवति। अहं तु मम ग्रामे उषितवान्, न्यूनातिन्यूनं 2-3 वर्षपर्यन्तम् अहम् उषितवान्। तस्मिन् समये अहं तु प्रतिदिनं रात्रिसमये आकाशस्य अधः एव निद्रां। तदनन्तरं सर्वं तत्र तु मम ग्रामे तु विद्युच्छक्ति अपि रात्रिसमये नास्ति एव। तस्मिन् समये उत्तमं महोदय। सम्यक् रूपेण द्रष्टुं शक्नुमः। अत्रापि अपि अहं प्रयत्नं करोमि, किन्तु किञ्चित् कष्टमेव। आं महोदय, लैट्स् अस्ति। यदि अहम् अत्र नार्थन् लैट्स् पश्यामि चेत् अहं दूरं गच्छामि। सिटी मध्ये न लैट्स् अस्ति चेत् नार्थन् लैट्स् सम्यक् रूपेण न पश्यामि। अत्र अहं सूर्य चन्द्र अत्यन्त सुन्दरं पश्यामि महोदय। चन्द्र भगवान् अत्यन्त समीपे अस्ति, नार्त् पोल् समीपे इत्युक्ते बहु పెద్దగా కనిపిస్తారు దగ్గరగా. ఏకదినం అహం పూజా కరోమి, లలితాదేవి ఉపరి చంద్రబింబం बहु सुन्दर अस्ति महोदय। आं फोटो प्रेषयामि। अस्तु। ग्रूप् मध्ये कृपया ग्रूप् मध्ये प्रेषयतु, अहमपि पश्यामि। अवश्यम्। अहं नमस्कारं मल्लीश्वरी महोदय। महोदय, बहु विषयं सन्ति फिन्लाण्ड् सम्बन्धे, किन्तु अहं अत्र समाप्तं करोमि। शब्दान् पठतु। रामः रामौ रामाः। प्रवेशपुस्तकं प्राप्तवती वा? न महोदय, न प्राप्नोमि। न महोदय, अहम् आगामि फेब्रुवरी मासे लेखिष्यामि। अस्तु। न, पुस्तकं तु अहं पुस्तकं प्राप्नोमि। पुस्तकं तु क्रीणातु। परीक्षा दातव्यम् आगस्ट् मासे वा नो चेत् फेब्रुवरी मासे वा, तत्तु अनन्तरं निश्चयं कर्तुं शक्नोति। अस्तु। आं महोदय। वदन्तु अन्यजनाः। कल्याणी महोदय, भवती अपि सङ्गणकज्ञा वा? आं महोदये, अहं भारतदेशेन सिस्को कार्यालये कार्यं कृतवती, नेट्वर्क् सेक्यूरिटी डेवलपर्। फिन्लाण्ड् देशेन अहं कार्यं कर्तुमर्थं रिसैन् कृतवती। अहम् सिस्को कार्यालये सम्यक् डे केर् अस्ति, सम्यक् कार्यालयम् अस्ति, उत्तम कार्यालयम् अस्ति। किन्तु प्रवीण् महोदय, अन्यदेशानि पश्यामि इच्छामि। अहं न द्रष्टुम् इच्छति। द्रष्टुम् इच्छामि। सः इच्छति। सः इच्छति, अहं न इच्छति। प्रवीण् महोदय उक्तवान्, यदि भवती न इच्छति चेत् अहं रिसैन् कर्तुं पाण्डिचेरी मध्ये योगाश्रमम् आरम्भं कृतवान्। सम्यक् अस्ति ऐडिया। अहं चिन्तयति
किञ्चित् वर्षं कार्यं कृतवान् चेत् तदनन्तरम् अहं योगा आमाम् इत्युक्ते ब्लाक्मेल् कर्तुं मम फिन्लाण्ड् आगच्छन्तु। न उत्तमः विषयः। भवती अपि यूरोप् सर्वं द्रष्टुं शक्यते, अवसरः लभते इदानीं। आं सम्यक् महोदय। अस्ति। अनन्तरं भवती भारतदेशं पुनरागच्छतु, अत्र योगाश्रमम् उद्घाटयतु। अपि करोतु प्रवीण् योगासनं। महोदये चिन्तयति अहं- आनन्दकुमार महोदय दृशि एक संस्थं स्थापयति, योगा मेडिटेशन् शिक्षणं करोति, अहं कृतवान् इति चिन्तयति। म्यूट् मध्ये- म्यूट्। मम संस्था तु किमपि नास्ति। आनन्द ब्रह्म अस्ति महोदय आनन्दब्रह्म इति संस्था नास्ति महोदय, एवमेव। ओ आनन्दब्रह्म इति रिजिस्टर्ड् नास्ति तत्र कुत्रापि। अत्र संस्कृतभारती एव, किन्तु अत्र यूट्यूब् मध्ये किमपि नामं दातव्यम्। अतः अहं चिन्तितवान् आनन्दो ब्रह्म, आनन्दमेव, आनन्दम् आत्मानन्दम् इति मम उद्देश्यः। आत्मानन्दमेव ब्रह्म इति। यदि अहम् एकसंस्थं स्थापयति चेत् कोऽपि मीटिङ्ग् कर्तुं समये हाल् फ्री अभवत्, बालभारती फ्री अभवत्, किञ्चित् सुलभः अस्ति इत्युक्ते अहं चिन्तयति महोदय, किञ्चित् समयं అవుతుంది కొంచెం। अत्र एवं भवति, श्वः करोमि इति चिन्तयामः चेत् श्वः तु कदापि न आगच्छति। श्वः आगच्छति वा कदापि? श्वः आगच्छति चेत् अद्य एव। वयं कदापि श्वस्तनदिने उपवेष्टुं न शक्नुमः। शक्नुमः वा? श्वः नास्ति। महोदय। अतः एव अद्य अधुना करणीयम्, अस्मिन् क्षणे करणीयम् इति मम चिन्तनं तु एवमेव। अधुना एव करणीयम्, अद्य एव करणीयम्, यत्र कुत्रापि। कारणं मम अनुभवमेव। अहं तु आजीवनं किमपि न कृतवान्। तत्सम्बन्धे एका तत्सम्बन्धे एक अत्युत्तम कथा अस्ति महोदय। एकदिन समयम् अस्ति चेत् अहं वदति महोदय, एक कथा अस्ति। अस्तु, प्रप्रथमं तु सर्वे अपि अवकाशं दद्मः। आं महोदय। वक्तुम् इच्छन्ति चेत् वदन्ति, नो चेत् अवश्यं भवती कथां वदतु। अत्र तु अस्माकं प्रयत्नं तु किमस्ति? अभ्यासं, सम्भाषण अभ्यासमेव। अतः सर्वे एकमेकं कृत्वा किमपि वक्तव्यं, दोषं वा अदोषं वा चिन्ता नास्ति। सर्वे वदति चेत् समीचीनं भवति। सर्वेभ्यो वदति पर्यन्तम् अहं कदा वदामि महोदय। अस्ति अवश्यं, किन्तु अत्र जनाः तु सन्ति। अहम् एका कथा वदामि महोदय। कः वदति? राज्यलक्ष्मी महोदय। वीडियो महोदय, कृपया प्रप्रथमं वीडियो आन् करोतु। अत्र तु 9 जनाः एव सन्ति। वीडियो अपि नास्ति चेत् नमस्कारः महोदय। वदन्तु। एकः कृषिकः अस्ति। तस्य पत्नी, एक पुत्रः, एक पुत्री अस्ति। एका पुत्री अस्ति। सः भूमि नास्ति, अन्यस्य सः भूमि नास्ति, अर्थं वदतु।
तस्य भूमि नास्ति। सः भूमि नास्ति अर्थं किम्? सः सः भूमि नास्ति। सः महिला नास्ति, सः रामः नास्ति, सः भूमि नास्ति। सः भूमि नास्ति। वाक्यं सम्यक् वा? అర్థమైందా మీకు నేను చెప్పిన మాట ఏంటాను? సహ రామః నాస్తి. అతనికి అనాలి కదా, అతనికి భూమి లేదు. సహ రామః నాస్తి అంటే అర్థం ఏంటి? మహోదయ సహ రామః నాస్తి. ఆయన రాముడు కాదు. సహ రామః నాస్తి అంటే అర్థం ఏంటమ్మా? అతనికి అనాలంటే దీనికి అర్థం చెప్పట్లేదు మీరు. సహ రామః నాస్తి అంటే అర్థం ఏంటి? సహ పురుషః నాస్తి, సహ కృష్ణః నాస్తి, సహ ఈశ్వరః నాస్తి. వినిపించట్లేదా మీకు? ఇస్తాను అదే అంటే అర్థం తెలియదా మీకు? సహ ఈశ్వరః అస్తి. అతనికి అతను ఈశ్వరుడు ఉన్నాడు. అతను ఈశ్వరుడు అయి ఉన్నాడు. నాస్తి అంటే అయ్యో, మీరు దశదిన శిబిరానికి రాలేదా మీరు ఎప్పుడును? మీరేం చేస్తారు? పరీక్షలు ఏమైనా రాశారా మీరు? ప్రవేశ రాశాను మహోదయ. అస్తి నాస్తి అర్థం తెలీదా మీకు? మరి సహ రామః నాస్తి అంటే సహా వద్దు పోని, సంతోషం నాస్తి అంటే సంతోషం లేదు. సహ పురుషః నాస్తి అంటే అంత కష్టమా? సహ పురుషః అంటే, సహ బాలకః అంటే, సహ బాలకః అతడు బాలుడు. సహ బాలకః అస్తి అంటే అతడు బాలుడై ఉన్నాడు. బాలకః నాస్తి అంటే అతడు బాలుడై లేడు. సహ బాలకః నాస్తి అంటే బాలకుడు, అతడు బాలకుడు కాదు, బాలుడై లేడు. కాదు. అట్లాగే సహ భూమి అంటే అతను భూమి కాదు కదా మీరు చెప్పదలుచుకున్న వాక్యం. అందుకని ఇంతలా ఎందుకన్నానంటే తెలియాలి మనకేం చెప్తున్నాం అన్నది. అంటే మనకి అసలు అది బేసిక్ అన్నమాట. సహా అన్నది అర్థం తెలియకపోతే బేసిక్ అది. అందుకన్నాను. లేకపోతే మీరు దశదిన శిబిరానికి రండి, లేకపోతే మీరు అక్కడ తెలుస్తాయి ఇవన్నీ కూడా. సహ బాలకః అస్తి, సా బాలికా అస్తి, తత్ పుష్పం అస్తి, తత్ చిత్రం అస్తి. ఇవన్నీ కూడా చాలా ఏమంటారు, బేసిక్. ఇవన్నీ కూడా చెప్పండి, కంటిన్యూ. తస్య భూమి నాస్తి అనాల మహోదయ. భూమిః నాస్తి. భూమిః నాస్తి. అన్యస్య భూమి స్వీకృతవాన్ సహ కృషిం కర్తుం ఫలసాయం అర్థం స్వీకృతవాన్. అర్థం దదా భూస్వామి స్వీకృతవాన్. భూస్వామి నః కృతే. భూస్వామి కృతే దత్తవాన్ దదాతి. కాలక్రమేణ కృషికः ఏకం ఎకరం భూమి క్రయణం కరోతి. एकः गृहम् अपि
क्रीतवान् ఉమ్. सः तस्य पुत्र्याः विवाहं कृतवान् तस्य पुत्राः विवाहम् अपि कृतवान् पुत्राः वा पुत्र्याः विवाहं कृतवान् पुत्राः विवाहं कृतवान् वा विवाहं कृतवान् पुत्रस्य पुत्रस्य एकं द्वे वर्षस्य अनन्तरं वर्षानन्तरं तस्य पुत्री एकः सुतः प्रसूतवती तत्कारणेन अनारोग्यं भविष्यत् प्राप्तवती तत्कारणेन सा मृतवती तस्य पुत्रः कृषिकस्य पुत्रः सन्तानं नास्ति तत्कारणेन सः भगिनेयः स्वीकरोति पालयति वर्धयति कालक्रमेण कृषिकः तस्य पत्नी मृतवन्तः बालकस्य भगिनेयस्य विमाता अपि मृतवती तत्कारणेन भगिनेयस्य जनकः तस्य सुतं स्वीकृतवान् क्रमशः तस्य जनकः मातुलः वृद्धाप्यं प्राप्नोति भगिनेयः पृच्छति मातुलः पृच्छति भूमि अहं भूमि स्वीकर्तुम् इच्छामि मातुलः न अङ्गीकृतवान् तत् कारणेन भगिनेयः न्यायस्थानं गतवान् शुद्धमेन महोदय वदन्तु अत्र कथा बृहत् कथा अस्ति गतवान् भवती किमर्थं वार्तालापं न करोति మీరు ఎందుకు మాట్లాడరు ఎందుకు కథలు చెప్పడం కష్టం కాదు మనకు కావాల్సింది కథలు కాదు మనం మాట్లాడాలి మామూలుగా రెగ్యులర్గా అందరూ మాట్లాడుతున్నట్టు మీరు కూడా మధ్యలో ఆవిడేదో కళ్యాణ్ గారు ఏదో ఫిన్లాండ్ దేశం గురించి చెప్తున్నారు మీకేం అడగాలనిపించలేదు ఆవిడ్ని అనిపించే ఉంటుంది మనసులో అడగండి అప్పుడు
ఆ మాట్లాడడం కావాలి. ఇప్పుడు ఇదంతా మీరు రాసారా, లేకపోతే కంటతా పెట్టారా, లేకపోతే అట్లాగా ఆన్ ద ఫ్లై చెప్తున్నారా మీరు? చెప్తున్నాను మహోదయ. మీరు రాసుకోలేదు. రాసుకోలే. అంటే మీకు మంచి ఫ్లో ఉంది కాబట్టి మాట్లాడండి, సంభాషణ చేయండి. మీరు సంభాషణ చేస్తే బాగుంటుంది కథ కన్నా కూడాను. ఎందుకంటే కథ అంటే ఓన్లీ మీకు మీరే ఆలోచించుకొని చెప్తున్నారు. కానీ సంభాషణ చేస్తే ఏమవుతుందంటే అప్పటికప్పుడు ఎలా మాట్లాడాలి. అది రాకే ఇలా చెప్తున్నాను మహోదయ. లేదు, అది చెయ్యాలి తప్పకుండా మీరు. నేను అందుకే అన్నాను, మీరు అందరూ వీడియో ఆన్ చేయండి, ఎదురుగుండా కనిపించండి, భయపడకండి, తప్పులు మాట్లాడండి. నేను ఇట్లా అంటాను అందరితోనూ కూడాను, తప్పులు మాట్లాడండి. మీరు తప్పులు మాట్లాడినప్పుడే సరి చేసుకుంటాం మనం. మీరు ఏమీ మాట్లాడకుండా మూలన కూర్చుంటే గనక, వీడియో కూడా ఆఫ్ చేసుకుని కూర్చుంటే ఎవరు సహాయం చేయలేరు. ఇప్పుడు మాట్లాడుతున్నాం కదా, ఇప్పుడు కళ్యాణ్ మాట్లాడుతూ ఉంటే మేము అందరం కూడా తలొక ప్రశ్న వేస్తున్నాం. అట్లా ప్రశ్న అది ఎందుకు రావట్లేదు మీకు? ఎందుకంటే మీరు నోరు ఇప్పట్లేదు కాబట్టి. నోరు విప్పండి, వచ్చేస్తుంది అంతే. ఒకసారి మీరు మాట్లాడిన మీకు వచ్చేస్తుంది అది. ఇక్కడ మీరు ఎన్ని వారాలు మీరు వచ్చినా సరే నోరిప్పకుండా కూర్చున్నంతసేపు రాదు. నోరైతే విప్పాలి. అందరికీ, మీకే కదా, అందరికీ అదే మాట్లాడాలి. మాట్లాడకపోతే ఎట్లా? అస్తు. ఇంకా ఉందా కథ? చాలాసేపు పడుతుంది ఇంకాను. కొంచెమే ఉంది మహోదయ. చెప్పండి, చెప్పేసేయండి, పూర్తి చేసేయండి. భగినేయః వాదనం వాదనం మాతులస్య వాదనం అహం పాలయతి పాలిత అహం మమ భగినేయః పాలితవాన్ వర్ధితవాన్. ఇదానీం తస్య భగినేయః ఇదానీం అహం వృద్ధः अस्ति. मम भगिनेयः मम न पालयति. तत्कारणेन अहं भूमि न ददामि. न्यायस्थानं न्यायस्थानमपि अङ्गीकृत्य न्यायस्थानं भगिनेयस्य वादनम् अङ्गीकृत्य తీర్పు ఏమంటారు, తీర్పు ఇచ్చింది. ఏం చెప్పింది అంటే భగినేయః జన్మతః అధికారి భూమి ఆర్జన్ భూమి భగినేయస్య పితామహస్య భూమి. తత్కారణేన తస్య పుత్రः పుత్రీ अपि अधिकारम् अस्ति. पुत्री मरणं प्राप्नोति चेत् तस्याः सुतः अधिकारी
तत् कारणेन भागिनेयः अधिक अर्थभाग भूमि भगिनेयस्य अर्थभागभूमि मातुलस्य इति उक्तवती इति कथा। अस्तु महोदय, धन्यवादः। धन्यवादः। अस्तु అంటే కథలు ఇది న్యాయం, ఇది కిం న్యాయం కిం ధర్మం. మనం కథలు చెప్పుకోవచ్చు, కానీ కథలు చెప్పుకుంటే సంభాషణ కాదు అన్నది నా ఉద్దేశం. ఇప్పుడు ఏదైనా కథ చెప్పాలి, కథ చెప్పుకోవాలంటే ఏదైనా చిన్నది చెప్పుకుని దాని మీద మనం చర్చిస్తే మన సంభాషణ జరుగుతుంది. చర్చ లేకుండా కథ చెప్పేసి బాగుంది అయిపోయింది అంతే కాదు. అలా కాకుండా ఏదైనా ఒక టాపిక్ తీసుకుని కొద్దిగా ఒక 2 నిమిషాలు ఇందులో చర్చ చేయొచ్చు మహోదయ. ఇప్పుడు ఎందుకు అలా చెప్పారు, ఏది న్యాయమో అని చెప్పచ్చు. कथा विषये चर्चां कुर्मः तर्हि तद् विषये। ప్రప్రథమం తు కథా మయా నా అవగతం. అంటే దాంట్లో ఏముందో అర్థం కాలేదు. వాళ్ళు కోర్టుకు వెళ్ళారు, కొట్టుకున్నారు, విడిపోయారు, అయిపోయింది అక్కడితో అంతే. నిర్ణయः అభవత్. అంటే అందులో నాకే ఇది కనిపించలేదు నాకు దాంట్లో. కథ అంటే దానికి ఏదో చివరిని మోరల్ ఉంటుంది. నేను న్యాయం చేశాను అందుకని నా జీవితం బాగుంది, అన్యాయం చేశాడు అందుకని రావణాసురుడు చచ్చిపోయాడు, అట్లా అట్లా ఏదో ఒకటి ఉంటే अहं चिन्तयति महोदय, प्रथमञ्च अहं सम्भाषणं कर्तुं चेत् कथं विवरण उत्तमम् अस्ति, सम्यक् रूपेण कर्तुं शक्नुमः। प्रथमञ्च कथं सम्भाषणं प्रारम्भं कर्तुं चेत् किञ्चित् क्लिष्टमस्ति, क्लिष्टम् अभवत् अहं चिन्तयति। अहं सूचयामि, एकं लघु लघु पुस्तकानि सन्ति, उपन्यासकः नावेल्स् इति संस्कृतभारत्याः, तानि पठन्तु सर्वे। तत्र व्यावहारिके कथं भिन्नभिन्नसन्दर्भेषु कथं पद उपयोगं वाक्यनिर्माणं भवति इति ज्ञातुं शक्यते। मम तु अतीव पर्याप्तम्। एकं प्रवेशिकः पुस्तकमपि पर्याप्तम्। भाषाविषये अतिरिक्त्य अन्यानि पठन्तु। सुलभपुस्तकमस्ति। सुलभपुस्तकमस्ति, अहं पठितवान् संस्कृतभारत्याः रक्तराङ्कवः इति डिटेक्टिव् नावेल्, लघु अस्ति। महोदय तादृश किञ्चित् कष्टं भवति। अत्र साहस्री अस्ति, सहस्रवाक्यानि सन्ति अत्र। न जानाति वा? साहस्री इति पुस्तकमस्ति, अहं दर्शयामि। व्यवहारिकसाहस्री। व्यवहारिकसाहस्री, व्यवहारिकसाहस्री इति अस्ति। हिंदी तेलुगु लिप्याम् अस्ति, द्वौ अपि अस्ति। विभक्ति वल्लरी विभक्ति न आवश्यकम्। एतत् सम्भाषणार्थं व्यावहारिकसाहस्री इति सम्भाषणार्थमेव। अत्र सर्वम् अस्ति। अत्र प्रातःकाले किं कर्तव्यम् इत्यादि। अत्र पश्यन्तु, शिष्टाचारः, परस्परमेलने, सरलवाक्यानि, सामान्यवाक्यानि, మిత్రమేళనే, ప్రయాణే అంటే ప్రయాణంలో ఉన్నప్పుడు, ప్రవాసతః ప్రతి నివర్తనే, ఛాత్రాః పరీక్షా సమయే, చలనచిత్ర దర్శనే అంటే సినిమా వచ్చిన తర్వాత ఎట్లా మాట్లాడుకుంటాము, స్త్రీ సంభాషణం, శిక్షక సంభాషణం, పాకశాలాయాం సంభాషణం, వేషభూషాః, కార్యాలయే సంభాషణం, ఆరోగ్యం. అంటే ఇక్కడ ఆంజనేయులు గారు చెప్పదలుచుకున్న విషయం ఏంటంటే ఉపకరణాలు చాలా ఉన్నాయి, సాధనాలు చాలా ఉన్నాయి, కానీ మనం కృషి చెయ్యాలి.
ఆ కృషి చెయ్యాలి అన్నదానికి సులభమైనటువంటి కృషి ఏంటి అంటే నోరిప్పడం ముందు. తత్తు భాషణేన సంభాషణం ప్రాప్తుం ఇట్లా శక్యం. మాట్లాడితేనే వస్తున్న విషయం అర్థమైంది గురుగారు నాకైతే. భాషణేన ఏవ సంభాషణం ప్రాప్తుం శక్నుమః. భాషణం మాట్లాడాల్సిందే గురుగారు, ఇంకా లేకపోతే ఏ దారి లేదు. నో మీరు ఎన్ని చదివినా ఏం చేసినా సరే నోరిప్పకుండా మాత్రం సంభాషణ రాదు. అన్యః గతి ఏమంటానంటే మీరు అన్యః గతి తప్పులు మాట్లాడండి. దశదిన నా మాట చెప్తాను అందరికి కూడా, వాళ్ళకి తప్పులు మాట్లాడండి అని చెప్తాను వాళ్ళకి. నేను తప్పులు మాట్లాడినప్పుడే దాన్ని సరిచేస్తాను. దాన్ని నువ్వు మాట్లాడకపోతే ఏమీ లేదు. ఇంకా ఏదో పాటలు విన్నట్టుగానే మాటలు కూడా వినడం అంతే. అట్లాగే హిందీ ఇది కూడా దేవనాగరి లిపిలో కూడా ఉంది, వ్యవహార సహస్రి, తెలుగు రాని వాళ్ళకి అందులో కూడా అదే ఉంది. గురుగారు ఇందాక కథలో భగనీయ అన్నారు, అసలు ఆ పదం ఉందా? అసలు అంటే ఏంటి? అసలు నీతో నేను మాట్లాడకూడదు. భాగినేయః మా ఇంటికి వస్తానని చెప్పావు నువ్వు. లేదండి, కొంచెం అత్తయ్య బాగాలేదు, అందుకే లేట్ అయింది. ఇప్పుడు ఉదాహరణకి భాగినేయ అంటే నాన్నగారి చెల్లెలు కొడుకు, మేనల్లుడు. మేనల్లుడు, అంతే కదా సార్? ఆమాం భాగినేయ భగినీ భగినీయస్య పుత్రః. భగిన్యాః పుత్రః. పిన్యాః భగిన్యాః పుత్రః. పిన్యాః పుత్రి కిం అస్తు. వదతు. భాగినేయి. భాగినేయి. అహమేక విషయం హసతి చేత్ వదతి మహోదయ. యదా గృహేణ పతి పత్ని అహమసామి చింతా మాస్తు. हसामि चेत् वदति महोदय, यदि गृहेण पति पत्नी संस्कृतेन वार्तालापं करोति चेत् न्यूनः विवादम् अभवत्. కారణం సంస్కృత మాధ్యమే నిందనం నాస్తి. నిందనం నాస్తి. తొందరగా పదాలు రావు కదా, ఆలోచించడం కోపం పోతుంది. తత్తు సత్యం. సంస్కృత మాధ్యమే అపి నిందా అస్తి, కింటు కిం అస్తి? మూర్ఖ, మూఢః, మందబుద్ధి. తత్తు సమీచీనం, శ్రవణేన సమీచీనం వర్తతే. एकस्य दिनं प्रवीण महोदय उक्तवान्, I love you संस्कृतेन किमपि वदति. अहम् उक्तवती, गुरुमहोदय पृच्छन्तु. भवान् सम्यक् उत्तरं वस्तुनि गुरुन् अडगंడి. స్నిహ్యామి, అహం స్నిహ్యామి ప్రియే, అహం స్నిహ్యామి. ప్రేణామి, స్నిహ్యామి. స్నిహ్యామి తు భిన్నం మహోదయ. అత్ర ప్రేమ ఇత్యుక్తే ప్రేణ इति किमपि पदमस्ति. प्रेमं करोमि इति अस्ति, किन्तु प्रेमं करोमि साधु एव. प्रीणामि वा इति पदमस्ति महोदय. प्रणयोस्तु. उत्तम प्रश्न. उत्तम प्रश्न. चिन्ता नास्ति, पश्यामः. दशदिनशिबिरं प्रारम्भसमये स्निह्यति अपि तदेव तदेव अस्ति, स्निह्यामि. कोऽपि भाषा शिक्षितुं समये इति प्रश्नः सर्वेभ्यो गच्छन्तु. आगच्छतु. स्निह्यति इत्युक्ते स्नेहं खलु महोदय. स्नेहं प्रेम नास्ति. प्रेम भिन्न विषयमस्ति. अत्र परमात्मा प्रति प्रेम अस्ति. प्रेमा तु जीवने सर्वम्. अहं तु चिन्तयामि प्रेम इत्युक्ते उन्नतम्, अत्युन्नतम्. स्नेहं वा द्वेषं वा क्रोधं वा किमपि स्वीकरोतु, प्रेम तु अत्युन्नत विषयमस्ति. तत्तु संस्कृतमेन कोष्टके तु स्नेह, इष्ट, प्रेम
समानं वा? अनुराग सर्वाणि अस्ति अनुराग अस्तु, समानं नास्ति। अनुरागमपि भिन्नमस्ति महोदय। भिन्नमस्ति अनुरागं तु मोहं, हम्म, स्नेहं तु भिन्नम्। हम्म, आसक्ति अनुरागम्, अत्र ममकारः इति। हम्म, अनुरागम् इत्युक्ते रागम् इत्युक्ते मोहः, ममकारं ममकारम् इत्युक्ते मम इति कारम्। हम्म। ममकारः। अस्तु, वस्तुतः अहं ह्यः परह्यः शृण्वन् अस्ति प्रभाकृष्णमहोदयस्य प्रवचनं प्रचलति खलु। इदानीन्तनकाले सः भाग्यनगरे एव अस्ति। सः रामायणं पाठयन्ति बालानां कृते, अभिनयं कृत्वा रामायणपारायणं तत्र सम्यक् वदति। तत्र अयोध्यकाण्डे कैकेय्या सह दशरथस्य सम्भाषणमस्ति। प्रिये प्रिये किम् आवश्यकं सर्वान् सम्यक् अभिनयं करोति। किमपि अहं ददामि तत्र कियत् वर्णना अस्ति एकैकम् उक्तवान् सः। सा अन्तः गतवती क्रोधप्रकोष्ठम्, एकवेणीं बद्ध्वा एवं कृत्वा गतवती किमपि अस्ति। अनन्तरं प्रिये प्रिये इति उक्त्वा सः अनुरोधं कृतवती, अहं मम प्राणमपि दातुम् इच्छामि भवत्याः कृते, किम् आवश्यकम् इति तद् दशरथः वदति एवमेव, मम प्राणमपि दातुम् इच्छामि, दातुं शक्नोमि, पृच्छन्तु किम् आवश्यकम् इति। दौर्बल महोदयस्य चित्रमुद्रणम् आवश्यकं महोदय। कोऽपि न कुर्वन्ति प्रोफेशनल् रूपेण। तत्र श्रुत्वा अहं पदपरिचयः बहवः आगच्छति। पदपरिचयः वर्धते, अस्माकं पदपरिचयः वर्धते सरलतया एवं पाठयति। भवन्तः यदि शक्यते चेत् प्रातःकाले भवति भारतस्य कालमानेन 6:30 तस्य प्रतिदिनं प्रचलति। रामायणं वा भारतं वा किमपि 1 घण्टापर्यन्तम् अत्र शृण्वन्तु, समयः लभ्यते तदपि उत्तमम्। अन्य कोऽपि वदति वा? एक वेब सीरीस् अस्ति महोदय, सर्वं शक्तिमयम् अपि आहा चैनल सर्वं शक्तिमयं सम्यक् अस्ति महोदय। संस्कृतं माध्यमेव नास्ति, तेलुगु अस्ति। सीरीस् नास्ति खलु, एतत् मूवी नास्ति महोदय, वेब सीरीस् अस्ति। सीरीस् अस्ति। सर्वं शक्तिमयं प्रियमणि सर्वेभ्यो सर्वशक्तिपीठा विहारं कृतवती तस्मिन् वेब सीरीस्। सम्यक् अस्ति महोदय। तेलुगु अस्ति। अहं प्रथमं दृष्टवान्, तदनन्तरं तु अहं विस्मृतवान्। उत्तमम् अस्ति। अहं बालबालिका अपि दृष्टवान्, उत्तमम् अस्ति। बालानां अपि सम्यक् एव, आसक्तिकरम् अस्ति। शक्तिपीठ अस्ति भारतदेशे। बहु कथा अपि अस्ति खलु, कथा प्रचलति अत्र। भर्ता पुत्रद्वयं वा पुत्री पुत्रः वा आं महोदय, रूपेण प्रचलति, अग्रे नयति। अस्तु, किञ्चित् समकालीन ड्रामा अस्ति, किन्तु शक्तिपीठ वर्णना बहु सुन्दरम् अस्ति। धन्यवादः, अहं पश्यामि महोदय। सर्वेभ्यो सर्वं शक्तिमयं सम्यक् अस्ति। एतत् चलनचित्रं वा वेब सीरीस्? आहा चैनल G5 वा? आहा मध्ये धारावाहिक, आहा मध्ये बहु उत्तमम् अस्ति महोदय। धारावाहिकम् अस्ति। एक शक्तिपीठं पश्यामि, अहम् अत्यन्त आनन्दं प्राप्तवती। अन्यत् अपि अस्ति, संस्थामाध्यमेन अपि चलनचित्राणि सन्ति, लघुचलनचित्राणि महोदय। तु नास्ति, अत्र आदिशङ्कराचार्य चलनचित्रमस्ति, पश्यन्तु।
तदपेक्षया प्रतिकृति एकमस्ति, पुण्यकोटि अस्ति, कार्टून् चलनचित्रम् अहं तत्र योजय चित्रं वा हा? सम्पूर्णचलनचित्रं सम्पूर्णचलनचित्रं फुल् लेन्त् सम्पूर्णचलनचित्रं प्रतिकृतिः सम्यक् अस्ति अहम् एकवारं दृष्टवान् किं किम् अस्ति प्रतिकृतिः एकमस्ति पुण्यकोटिः कार्टून् अस्ति प्रथमं कार्टून् नेट्वर्क् बुक् मै शो तत्र द्रष्टुं शक्यते स्ट्रीम् बुक् मै शो स्ट्रीम् अहं चिन्तितवान् एकवारम् अत्र केनेडी स्कूल् मध्ये प्रांशुपालं पृष्टवान् एकवारं तेभ्यः दर्शयामि इति परन्तु नाभवत् किमपि भिन्न अन्यत् कार्यक्रमे व्यस्ता अस्ति सा कर्तव्यं महोदय एकवारं कर्तव्यं पुण्यकोटि दर्शयामः एकवारं सम्यक् अस्ति अहं पुण्यकोटि तु द्रष्टुं शक्यते कतिवारमपि द्रष्टुं शक्यते अहं तस्य लिङ्गं प्रेषयिष्यामि अहम् अस्माकं समूहे शृङ्खला लिङ्गमपि महोदय दोर्बळ महोदय तदेव उपयोगं करोति लिङ्गं वा लिङ्गं सः उपयोगं करोति इत्युक्ते लिङ्क् लिङ्गं सः लिङ्गम् उपयोगं लिङ्गं पदम् उपयोगं करोति लिङ्गं तु सम्यक् नास्ति लिङ्कं तदेव अनुसरणं करोमि सः यदि शृङ्खला इति वदन्ति लिङ्गम् इति पदस्य एतदपि अर्थम् अस्ति वा इति सः उपयोगं कृतवान् महोदय सः तु हास्यं करोति महोदय तत् पश्यतु चलनचित्रं पश्यन्तु एकवारम् अस्माकं वर्गस्य कृते दर्शयतु महोदय कृपया तत् चलचित्रं किं पुण्यकोटि वा पुण्यकोटिः यूट्यूब् मध्ये अस्ति वा महोदय न यूट्यूब् मध्ये नास्ति बुक् मै शो स्ट्रीम् तत्र रेण्ट् कर्तुं शक्यते इवన్నీ అయితే నాకు తెలియవే రావట్లేదు एवं वा अस्तु तत्तु प्रथमं कार्टून् मूवी अस्ति एकः ತಲತಲಾಂತರಗಳಿಂದ ಕೇಳುತ್ತಾ ಬಂದಿರುವ ಮತ್ತು ಮುಂದಿನ ತಲೆಮಾರು ಕೇಳಲೇಬೇಕಿರುವ ಕಥೆ एतत्तु कन्नड महोदय पुण्यकोटि अस्ति महोदय अहं मै शो स्ट्रीम् संस्कृतमध्ये अस्ति वा पूर्ण संस्कृतं मूवी एव अहं बहुवारं दृष्टवान् मम छात्रेभ्यः अपि श्रावितवान् यूट्यूब् मध्ये नास्ति महोदय Welcome in this series of videos we are going to watch the movie all these people were your voice तदेव so it came together जातः सेतुः निर्मितः ये अभियन्तारः दक्षाः कर्मकराः तथा ये अहोरात्रं तदर्थं कृतप्रयत्नाः भवतां सर्वेषां मम अभिनन्दनानि आवेरी इदानीम् अस्मदधीना तेन सेतुना पारस्थं निगूढवनमपि सद्यः सुगमं जातं गच्छामः वनानि अस्मद्वशे कुर्मः ततश्च शीघ्रं तानि उत्तुङ्गगिरिशिखराण्यपि हे ग्रामवासिनः इदानीम् आकाशं किल अस्माकं सीमा अपि च आकाशात् परम् अस्माकं सीमा तस्मात् हे ग्रामवासिनः कस्मात् मूर्ख लीलाजी
भो बान्धवाः सावधानं तिष्ठत सावधानं तिष्ठत अग्रे भविष्यन्ति तमोमय दुर्दिनान्येव भो ग्रामस्थाः शृणुत मम वचनं भविष्यति काले अवश्यमस्माभिः पश्चात्तापः भवेत् सेतुद्वारा निसर्गनाशः भविता अग्रे गाढान्धकार इव पश्यामि यतः अनेनैव सेतुमार्गेण गत्वा परशुहस्ताः क्रूराः वृक्षान् छेदयन्ति तदाश्रितान् पशु पक्षि मृगादीन् स्वस्थानात् निष्कासयन्ति हे मूर्खाः आश्रितामेव शाखां छेदयन्ति किम् मन्दं वदय अस्ति महोदय साक्षात् एव द्रष्टुं शक्नोमि साक्षात् एव द्रष्टुं शक्नुमः सम्पूर्णमस्ति वा अत्र आम् आम् सम्पूर्णमस्ति चेत् प्रथमं तु अहं यूट्यूब् मध्ये अस्ति अत्र स्थापितं स्यात् प्रथमं तु न आसीत् अहं क्रीतवान् मम महोदय एतत् चिरकालिकः स्वप्नोऽयं सफलो जातः एतत् ट्रैलर् निर्मितः निमेषद्वयमेव एतत् निमेषद्वयमेव तत्र अस्ति अस्तु किञ्चित् शोधनं कुर्मः अहं प्रेषयिष्यामि इदानीमेव प्रेषयिष्यामि अनन्तरं किमस्ति महोदय अन्यचित्रं किं प्रतिकृतिः इति अपि अहम् आन्लैन् मध्ये दृष्टवान् प्रतिकृतिः अच्छा प्रतिकृतिः प्रतिकृति अर्थात् प्रतिकारं न प्रतिकारं नास्ति प्रतिकृतिः इत्युक्ते कापी रैट् किमपि भवति कापी rewrite the story something related to Pratikruti is a copy, like making another copy of the same story or same grantha like that. Tadapi samyak asti. Lagum full length movie. Aham तत्र शृङ्खला अत्र प्रेषितं पुण्यकोटि विषये प्रतिकृति अपि एकवारं पश्यन्तु वाट्सप् गणमध्ये ग्रूप् मध्ये प्रेषयतु महोदय अस्तु तदपि अन्वेषणं करोमि प्रतिकृति तस्यापि अस्तु प्रेषयतु महोदय चिन्ता नास्ति अनन्तरं प्रेषयिष्यामि अग्रे सरामः मा स्मरतु मा विस्मरतु चिन्ता मास्तु अहं प्रेषयिष्यामि प्रतिकृति अपि कुत्र अस्ति अहं दृष्ट्वा पुण्यकोटि तु इदानीमेव प्रेषितं तत्र पश्यन्तु वयं तत् चित्रं पश्यामः आगामि सप्ताहे चर्चा करें चर्चां कुर्मः महोदय एतत् पुण्यकोटि तु बेङ्गलूरु नगरे एकः IT उद्योगी एव तत् सर्वं तस्य सेविङ्ग्स् व्ययी कृत्वा एतत् निर्माणं कृतवान् तस्य गूगल् फण्ड् अपि कारितवान् तत्र अहमपि किञ्चित् दानरूपेण दत्तवान् कोविड् समये एतत् अभवत् तथा समये अपि अहं जानामि एतत् कदा आगमिष्यति अनन्तरं रिलीस् अभवत् तस्य सम्यक् अस्ति मम चिन्तनमस्ति एतत् यदि चलनचित्रमन्दिरे पश्यामः चेत् सम्यक् अस्ति इति परन्तु तत्र रिलीस् न अभवत् OTT माध्यमेन रिलीस् अभवत् न गमिष्यामि
OTT माध्यमे रिलीस् अभवत् चेत् उत्तमम् अस्ति। परन्तु ये नास्ति रिलीस् न अभवत् तस्य कोऽपि स्वीकर्तुं न किमर्थं न स्वीकरोतु महोदय? ते तु कियत् मूल्यम् अस्ति तद् पश्यति खलु न महोदय, अनुमति नास्ति इति चिन्तयामि। तत्र रेण्ट् कृत्वा द्रष्टुं शक्यते महोदय, बुक् मै शो। OTT मध्ये तु एवं भवति। प्रथमं तु कति जनाः पश्यन्ति इति किमपि डिमाण्ड् अस्ति खलु। उत्तमचित्रम् अस्ति चेत् ते क्रीणन्ति, नो चेत् अप्लोड् कृत्वा स्थापयन्ति, पश्यन्ति चेत् धनं मिलति, न पश्यन्ति चेत् धनं न मिलति। OTT माध्यमे एवं व्यापारं भवति। तत्रापि चलनचित्रं न्यूनातिन्यूनं 15 निमेषपर्यन्तं पश्येयुः, अनन्तरमेव धनप्राप्तिः, चेत् धनं न ददाति, एवं भवति। अतः एव अत्र पश्यन्तु, OTT मध्ये शार्ट् फिल्म्स् अस्ति, जानाति वा? किमपि चानल् मध्ये गत्वा शोधनं करोतु शार्ट् फिल्म् इति, सार्धनिमेषपर्यन्तम् अपि सन्ति, तत्र जनाः स्थापयन्ति, बहवः सन्ति एतानि शार्ट् फिल्म्स्। एतत्तु संस्कृत मूवी खलु, जनाः तावत् जनाः न सन्ति द्रष्टुम्, अतः एव ते अपि निर्मातृः अपि जानन्ति महोदय, कथं करणीयम् इति, धनं कथं प्राप्तुं शक्नुमः इत्यपि ते जानन्ति एव, किन्तु किमपि समस्या अस्ति, क्लेशः अस्ति, अतः एव। संस्कृतभारती अपि आयोजनं करोति शार्ट् फिल्म्, संस्कृत शार्ट् फिल्म् इति स्पर्धा अपि कारयति। शार्ट् फिल्म् कुर्मः वा? संस्कृतभारती संस्था, संस्कृतभारती किमर्थं? वयं कुर्मः। वयं कुर्मः। अत्र किमपि इच्छा अस्ति चेत् वदन्तु। चिन्तनं तु नास्ति, फिनान्सिङ्ग् तु अहं करिष्यामि, किञ्चित् चिन्तयन्तु कथा कथं भवेत्। अत्र मम चिन्तनं तु महोदय, सोशियल् कथा स्वीकृत्य एव करणीयं महोदय। वयमेव स्थापयामः। भवान् उक्तवान् खलु, डिटेक्टिव् कथा अस्ति संस्कृतमाध्यमे, एवं भवेत्, अतः एव जनाः पश्यन्ति, आसक्तिः भवति। आसक्तिः आवश्यकं। तत्र नटी जनानां विषये तु किञ्चित् चिन्तनमस्ति। तदनन्तरं डब्बिङ्ग् विषये संस्कृत उच्चारण सम्यक् रूपेण करोति, ते आवश्यकं भवति। तदनन्तरं सम्भाषण रचना अपि कर्तव्यम्, एतद्विषये अपि किञ्चित् कृषि आवश्यकम्। अन्यत् सर्वं तु सुलभमेव, शूटिङ्ग् इत्यादि विषयं तु सुलभमेव, अतः प्रप्रथमं तु कथाविषये चिन्तनीयम्। कथा किञ्चित् थ्रिल्लर् वा सस्पेन्स् वा? आं महोदय, इदानीन्तनकाले पश्यन्तु, अहं तु OTT मध्ये अत्यधिकं पश्यामि चलनचित्राणि। अधिकाधिकं तु सर्वाणि चित्राणि थ्रिल्लर् वा सस्पेन्स् वा चलति। वेब् सीरीस् अपि पश्यन्तु, रियल् स्टोरीस् इति स्वीकृत्य वेब् सीरीस् चलति, जनाः पश्यन्ति। अत एव रियल् स्टोरी किमपि स्वीकृत्य
करणीयं। संस्कृतप्रचारं कर्तव्यम् इति वदामः चेत् एवमेव कर्तव्यम्। अत्र शङ्कराभरणम् अस्ति। शङ्कराभरणं संस्कृतभाषायां परिवर्तनं कुर्मः वा? जनाः पश्यन्ति वा इति किञ्चित्। शङ्कराभरणं शङ्कराभरणम् इति चलनचित्रम् अस्ति खलु, तस्य चित्रस्य संस्कृतीकरणं कुर्मः चेत्, संस्कृतभाषायां परिवर्तनं कुर्मः चेत् जनाः पश्यन्ति वा? चिन्तनीय विषयः। तदनन्तरम् अस्तु पश्यन्ति इति वयं चिन्तयामः चेत् परिवर्तनार्थं भाषण सम्भाषण लेखन अनुवादं सम्भाषणलेखनं तु किञ्चित् कष्टविषयमस्ति। बाहुबली संस्कृतीकरणं कृतवान्, सः तस्य पश्यति जनाः। సంస్కృతీకరణం कृतवान् वा? कः कृतवान्? అది చేస్తే చూస్తారు. బాహుబలి చేస్తే పర్వాలేదు చూస్తారు. బాహుబలి చలనచిత్రం కుర్మः चेत् जनाः पश्यन्ति, किन्तु सः अस्माकं कृते ददाति वा चित्रं? न ददाति। अत्र एवं प्रेषयितुं शक्नोति चेत् संस्कृतमाध्यमे सः स्वयमेव करोति। अन्यानां प्रति तु अवश्यं न ददाति। न अवश्यं न ददाति। एतत्तु बृहत् खलु, बृहत् व्ययी बड्जेट्। उत्तमचित्रमपि महोदय, अत्युत्तमचित्रमस्ति। अत्र स्टेक्स् इति वदामः खलु, अत्र एकैकस्य पात्रस्य विशिष्टमस्ति, वैशिष्ट्यमस्ति, सम्यक् अस्ति। न एवमेव नास्ति। अत्र स्टेक्स् इत्युक्ते गुड्विल्, गुणत्वम् अस्ति। अतः वयं किमपि गुणत्वरूपेण न्यूनं कुर्मः चेत् तस्य स्टेक्स् तु अतः एव नष्टः भवति खलु, तस्य गुणस्य नष्टः भवति खलु। బాహుబలి కార్టూన్లు వస్తున్నాయి, దానికి కూడా కాపీరైట్ తీసుకోవాలి. అంత సులభం కాదు. బాహుబలి అనలాంటిది అసలు అది బ్రాండ్, అది దాన్ని చేయలేము మనం, అలాంటివి చేయలేము మనం. ఇప్పుడు శంకరాభరణం కూడా ఒకసారి నేను కె విశ్వనాథ్ గారితో మాట్లాడుతున్నాను. సార్ మా ఇంటికి వచ్చారు, మా ఇంట్లో ఉన్నారు, ఒక వారం రోజులు ఉన్నారు ఆయన. ఆయనతో అడుగుతూ మాట్లాడాను, ఆయన్నే అడిగాను, సార్ ఇంకోటి తీద్దాం సార్ అని చెప్పేసి. సార్ ఏమనుకుంటున్నావు నువ్వు? నేనే తీయలేను ఇంకోసారి. అది అట్లా కుదిరింది అంతే. అప్పుడు అంతేగాని అది అలా అనుకుంటే ఏది అవ్వదు, అట్లా అవుతుంది అంతే. అప్పుడు ఆ సోషియల్ పరిస్థితి అపి ఏవమస్తి. కోపి సంగీత శిక్షణం న స్వీకరోతి, తస్మిన్ సమయే తస్య तादृशस्य चित्रस्य आवश्यकता अस्ति। तदेव आवश्यकता आसीत्, तदेव तस्य इच्छाशक्ति अभवत् तादृशः। अस्तु, उत्तमं। चलनचित्र चर्चा चलनचित्रस्य विषये चर्चा। राज्यलक्ष्मी महोदय, भवती तु किमपि न उक्तवती। वदतु, अद्य किं कृतवती, प्रातःकालतः किं कृतवती तदेव वदतु। किमपि वदतु महोदय। किं कृतवती, किं करिष्यति अद्य मध्याह्ने, अनन्तरं किं करिष्यति? अद्य उपवासं वा?
अद्य खादति वा न खादति वा? वदतु अल्पाहारं वदतु अभवत् वा महोदये। राजलक्ष्मी महोदये? अल्पाहारम् अभवत् वा? బ్రేక్ఫాస్ట్ చేశారా అని అడుగుతున్నా. నన్ను అడుగుతున్నారా? అడుగుతున్నాను. రాజలక్ష్మి మహోదయ అంటే మీరే కదా? అహం అల్పాహారం ఖాదామి. खादितवती। तावदेव। कः विशेषः अद्य अल्पाहारे? कः विशेषः? किम् अल्पाहारं कृतवती? रविवासर अल्पाहारः विशेषमस्ति वा किमपि? इड्ली वा दोसा वा किं कृतवती? दोसा अल्पाहारम्। आहा। पद्मावती महोदये। पद्मावती निद्रा आगच्छति वा? निद्रा आगच्छति? निद्रां प्राप्नोति वा? न महोदय, अहं शृणोमि। अहम् एकं विषयेन वक्तुम् इच्छामि महोदय। अहम् इदानीम् एकं समूहमध्ये मिलितवती। स्वराभिषेकम्। उत्तमं। तत् समूहे प्रातःकाले 8:00 12:00 अन्नमाचार्यकीर्तनानि गात्वा प्रेषणीयं महोदय। ओ सत्यम्, उत्तमं। तदनन्तरं 5:30 12:00 5:00 एकं महिला या पुरुषः एकं विषयानि गीतानि गानीयम् इति उक्तवन्तः। तत् विषयानि वयं गात्वा प्रेषणीयं महोदय। अत्र अस्तु। चलनचित्राणि गीतानि आडियो रिकार्डिङ्ग् अपि? आं महोदय। अस्तु। अत्र किमपि रागं स्वीकृत्य वा? न महोदय, केवलं चलनचित्रगीतानि। एकं विषयं मातृदेवता विषयानि एकं दिनम्, एकं दिनं कृष्ण एक्टर् चलनचित्रगीतानि। अवगतम्। अस्तु। अत्र भवती उक्तवती स्वराभिषेकम् इति खलु? महोदय। अभिषेकम् इत्युक्ते अहं चिन्तितवान् किञ्चित् सङ्गीतज्ञानिनः अन्नमाचार्यकीर्तनानि भवन्ति न महोदय? अस्तु, किन्तु अत्र अभिषेकम् इत्युक्ते स्वरं विषये। स्वरं विषये सार्ध-10 12:00 किं भवति? अन्नमाचार्यकीर्तनानि अस्तु చెప్తారు महोदय। कीर्तनानां समर्पणमेव। किन्तु अहं चिन्तितवान् किमपि रागं स्वीकृत्य, चिन्तयन्तु मोहना इति रागमस्ति, मोहनरागगीतानां समर्पणम् इति अहं चिन्तितवान्। एतत् समीचीनं भवति। एकं कीर्तनं गृहीत्वा एकम् अध्यापकः अस्ति महोदय, भवती शिक्षणं ददाति महोदय। 12:10 तः 10:30 तः 12:00 अनन्तरम् एकं गीतं प्राक्टीस् कृत्वा
सार्ध अष्टदिन अष्टवादनतः सार्धनव वादनपर्यन्तं प्रेषणीयम्। ఇప్పుడు మాట్లాడారు మరి పలకరిస్తే మాట్లాడారు కదా, మీరంతా మీరు మామూలుగా కామ్గా కూర్చున్నారు. అంటే నేను వింటున్నాను, అవకాశం ఇస్తే మాట్లాడతాను. నాకెవరు ఇచ్చారు? నేను మాట్లాడిస్తాను, మీరు కూడా మాట్లాడండి. ज्वाला महोदये भवत्याः कुत्र वसति? ज्वालादेवी महोदये, भवती कुत्र वसति? జ్వాలా గారు మీరు ఎక్కడుంటారు అని అడుగుతున్నారు. म्यूट मध्ये अस्ति महोदये. అదే ఒకటి తీలేకపోతున్నా. తీసి వసామి, అనకాపల్లి జిల్లా నరసీపట్నం వస్తాం. भवत्यः कथं सन्ति? सम्यक् अस्ति महोदय. अल्पाहारं खादत्? अल्पाहारं ओट्स् मिल्क् क्षीरं ओट्स्. क्षीरं ओट्स्. ओहो. కించిత్ నాకు భయం అంతకన్నా, అన్ని తెలిస్తే గానీ భయం వేస్తుంది మాట్లాడడం. భయం కేవలం ఓట్స్ ఏవ खादितवती वा? ఓట్స్ खादितवती. ఫలాని నా खादितवती वा? ఏంటండి? ఫలాని నా खादितवती वा? ఫ్రూట్స్ తినలేదా అని అడుగుతున్నా. క్షీరం ఓట్స్ खादितवती खादामि. खादितवती खादामि. कल्याणी महोदये, भवान् नगरे नगरतः कुत्र दूरम् अस्ति? लण्डन् बहु दूरम् अस्ति. विमानमाध्यमे 3 घण्टा, बहु दूरं. लण्डन् UK देशम् अस्ति. अहम् ओलु नगरे, अहं फिन्लाण्ड् देशे ओलु नगरं वसामि. परन्तु यूरोप् मध्ये अस्ति न लण्डन् अपि? आम् महोदय, आम्. लण्डन् इति कारणेन उक्तवती. यूरोप् नास्ति, यूरोप् उपरि. लण्डन् तु शाङ्गन् नास्ति. भवती फिन्लाण्ड् तः लण्डन् गन्तुम् इच्छति चेत् वीसा आवश्यकं भवति. आम् महोदय, वीसा आवश्यकं भवति. प्रवेशपत्रम् आवश्यकं. प्रवेशपत्रं देशीय प्रवेशपत्रम्. इदानीन्तनकाले तत् निर्गतः खलु, यूरोप् यूनियन् तः इंग्लैंड निर्गतः. प्रथमम् आसीत् पृथक्, तस्य करेन्सी पृथक् आसीत्, परन्तु यूरोप् यूनियन् समूहे इंग्लैंड अपि आसीत्. अनन्तरम् एग्जिट् अभवत्. यूके तु बहु स्वल्पकालमेव तत्र स्थितः भवति. तदनन्तरं झटिति बहिः आगतवती. इदानीं तत्रापि निर्वाचनं प्रचलिष्यति. भारते निर्वाचनम्, इंग्लैंड देशे निर्वाचनम्, अमेरिका देशे निर्वाचनम् अस्मिन् वत्सरे, अस्मिन् वत्सरे 24 अस्मिन् वत्सरे एव, परन्तु भिन्न जुलै मासे इति चिन्तयामि. जुलै मासे इंग्लैंड देशे निर्वाचनं भविष्यति.
अनन्तरं डिसेम्बर् मासे अमेरिकायां निर्वाचनं। महोदय निर्वाचनम् अर्थात् किम्? इत्युक्ते एलेक्षन्स्। अहं चिन्तयति आञ्जनेयुलु महोदये अमेरिका गच्छन्तु। गच्छति। एकश्लोकमस्ति भगवद्गीतायाम् अहं वैश्वानरो भूत्वा प्राणिनां देहम् आश्रितं प्राणापानसमायुक्तं पचम्यान्नं चतुर्विधम् इति श्लोकम् अहं जानामि। अहं चिन्तयति पचनम् अर्थात् खादितुम् इत्युक्ते एकस्य दशदिन सम्भाषणं शिबिरं समये एकस्य दिनं गुरुमहोदये एक उदाहरणं वदतु उक्तवन्तः। तस्मिन् समये अहं उक्तवती यदा बुभुक्षा भवति चेत् अहं पचनं करोति। अहं चिन्तयति पचनम् अर्थात् खादितुम्। गुरुमहोदय हसितवान्। इदानीम् पचनमर्दनं किं महोदय? सामान्य व्यावहारिक तु पचनम् इत्युक्ते करणमेव, भोजनं వంట చేయడం तदेव। किन्तु तस्मिन् श्लोके तत्र भावार्थः अस्ति जीर्णं करोमि इति। अहं वैश्वानरो भूत्वा पचनम् इत्युक्ते तत्र यद् भवान् उक्तं तदहं जीर्णं करिष्यामि। पचामि अन्नं चतुर्विधरूपाणि यद् भवान् स्वीकृतवान्। वयं चतुर्विधरूपः भोजनं स्वीकृतवन्तः खलु। चर्वणम् एकम् अस्ति, चोष्यं लेह्यं तादृशं। तत् सर्वम् अहं पचामि इति अहं जीर्णं करोमि इत्यर्थः तत्र। भक्ष्यं, भोज्यं, चोष्यं, लेह्यं चतुर्विध। परन्तु व्यवहारिके पचनम् इत्युक्ते अस्माकं स्थालिकां स्थापयित्वा यद् करोति खलु, उप्मा पचनम्, इड्ली पचनं, निर्माणमेव पचनं। किन्तु महोदय इदानीं दिने सर्वेभ्यो स्पून् मध्ये पचनं करोति चेत् चोष्यं लेह्यं अस्ति खलु। अस्तु, तदपि अस्ति। स्पून् माध्यमे खादति चेदपि तत् कथम् आस्वादनं भवति तद्। डाइजेशन तु पाचनम् अस्ति। भवान् गुलाब जामुन स्वीकरोति, किं करोति? गुलाब जामुन नास्ति, ऐस् क्रीम्। च्यवनप्राश अस्ति खलु। लेह्यं च्यवनप्राश। अस्ति वा? चतुर्विध भोजनम् अस्ति, चतुर्विध एव। किमपि खादतु तत् चतुर्णां पद्धत्या अन्तः गच्छति। चर्वणं वा नो चेत् भक्ष्यं, भोज्यं, भक्ष्यमिति ओदनं महोदय। भक्ष्यं ओदनं भक्ष्यं भोज्यमिति मधुरं। भक्ष्यं भोज्यं समानं भवति। तत्र भिन्नं किमस्ति अहं लेह्यं चोष्यं सम्यक्तया न जानामि, किन्तु लेह्यं तु ऐस् क्रीम्। ऐस् क्रीम् तु लेह्यं, नो चेत् औषधं। च्यवनप्राश औषधं तु लेह्यं भवति, चोष्यं तु चोषणं भवति इति। नमलडमु खादामः खलु तद् इक्षुः, शुगर् केन् कोरकडं। इक्षुः यदा खादामः तद् शोच्यमस्ति। भोज्यं वा? चर्वणं नास्ति। ताम्बूलचर्वणम् इति वदति न? भक्ष्यं, भोज्यं, लेह्यं, चोष्यम्। अत्र चोषणम् इत्युक्ते अहं मन्ये एवमेव इति।
शोष्यं भवति यदा इक्षुदण्डं खादति तद् शोष्यमस्ति। शोष्यं भवति शोष्यं भवति। लेह्यं तु టీ एवं లాంటి ఓకే కొరకడము అదే కొరకడము నమలడము మింగడము అదే నమలడము అదే కొరకడము నమలడము మళ్ళీ నాకడం నాకడము పీల్చుకోవడం అండి ఇంకోటి. అంటే శోష్యం అంటే ఆమ్రఫలం పీల్చడం పీల్చడం ఆమ్రఫలం. పచామి అన్నం చతుర్విధం పచామి అన్నం చతుర్విధం. ఆ శ్లోకం మధ్యంలో పచామి అర్థాత్ ఖాదితుం. खादितुं नास्ति। जीर्णं। जीर्णं జీర్ణం పచామి అర్థాత్ జీర్ణం. जीर्णं तत्र जीर्णं करिष्यामि शक्तिं किं भवति पचामि इत्युक्ते वयं तु खादामः किन्तु पचनम् इत्युक्ते शरीर उपयोगार्थं परिवर्तनं करोमि इति अत्र पचनं भवति। अत्र जठर अग्निरूपेण स्थित्वा परिवर्तनं कृत्वा शरीर उपयोगार्थं यत् आवश्यकं तत् करिष्यामि इति। शरीर उपयोगार्थं साक्षात् अन्नं दद्मः चेत् ऐस् क्रीम् दद्मः चेत् किमपि न भवति। अत्र भिन्नं भिन्नं कृत्वा समर्पणीयं भवति शरीरार्थं। तत्र जीर्णकोशे अपि अन्यत् रूपेण पचनमेव भवति। तद्विषये सः वदति जीर्णकोशे यद् भवति तद् पचनं। तत् पचनमस्ति पचनं तादृशमेव। అహం గృహేణ పచనం కరోతి తదపి కృష్ణ భగవాన్ అంతర్పచనం करोति। అంతఃపచనం కరోతి. నివేదన చేసే తప్పుడు చెప్పే మంత్రంలో కూడా ఈ భక్ష్యం భోజ్యం చోష్యం లక్ష్యం అని చెప్తారు కదా, అందుకని నేను పర్టికులర్ గా అడిగి తెలుసుకున్నాను. అంతర్పచనం నాస్తి అంతఃపచనం. భక్ష్యం పచనం నాస్తి. అహం ఏక లఘు కథం वक्तुम् इच्छामि महोदय. लघु कथम् एकस्य एक लघु कथनं कथाम् इति स्त्रीलिङ्गपदं। कथां वक्तुम् इच्छामि। कथां वक्तुम् इच्छामि। एकस्य दिनं एक युवकः धर्मराज महोदय समीपे आगतवान्। कृपया भवान् दानं करोतु इति उक्तवान्। धर्मराज महोदय उक्तवान् कृपया श्वः आगच्छन्तु, अहं दानं कृतवन्तः करिष्यामि। तस्मिन् समये समीपे भीम महोदय आसीत् भीम महोदय आसीत्। भीम महोदय इति हसति। भीमः हसितवान्। धर्मराज महोदय क्रोधः अभवत्। किमर्थं हसितवान् इति पृष्टवान्। तस्मिन् समये भीममहोदय उक्तवान् श्वः भवान् श्वः जीवयिष्यसि ग्यारण्टी अस्ति वा इत्युक्ते अहं हसामि। गुरुमहोदये उक्तवान् किमपि कार्यं कृतवान् चेत् अधुना कुर्मः तस्मिन् समये इति कथा अहं चिन्तयति। अत्र एकः महोदयः उक्तवान् श्वः भवान् द्रष्टुं शक्नोति वा? श्वः भवान् स्थातुं शक्नोति वा? भवान् श्वः निवसितुं शक्नोति वा? नास्ति। श्वः तु कदापि न आगच्छति।
अद्य एव श्वः तु श्वः दूरे अस्ति श्वः आगच्छति चेत् अद्य भवति अतः एव सः उक्तवान् अद्य एव करोतु किमपि कर्तव्यं चेत् अद्य एव करोतु श्वः विषये वयं प्रणालीं कर्तुं शक्नुमः प्लान् कर्तुं शक्नुमः किन्तु किमपि करणीयं चेत् अद्य एव करणीयम् इति कथा अहम् अत्यन्त सः रोचते स्म। को वा जीवति को वा म्रियते को जानाति एकवाक्य कथा अत्यन्त सम्यक् अस्ति। अस्तु धन्यवादः समयः जातः आगच्छामः एकता मन्त्रः अनन्तरं शान्ति मन्त्रः कृपया गायन्तु अहं गायामि वा महोदय? गायन्तु यं वैदिका मन्त्रदुषः पुराणाः इन्द्रं यमं मातरिश्वानमाहुः वेदान्तिनो निर्वचनीयमेकं यं ब्रह्मशब्देन विनिर्दिशन्ति दैवायमीकं शिव इत्योचन् यं वैष्णवा विष्णुरिति स्तुवन्ति बुद्धस्तथार्हन्निति बौद्धजैनाः चक्षुः अकालेति च सिद्धसन्तः साकेति केचित् प्रकृतिः कुमारः स्वामीति मातेति पितेति भक्त्या यं प्रार्थयन्ते जगदीशितारं स एक एवं त्रिपुरद्वितीयः। अस्तु धन्यवादः। धन्यवादः शान्ति मन्त्रः कृपया गायन्तु शान्ति मन्त्रः अहं गायामि महोदय। गायन्तु ॐ सर्वे भवन्तु सुखिनः ॐ सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत् मा कश्चित् दुःखभाग् भवेत्। ॐ शान्तिः शान्तिः शान्तिः। ॐ शान्ति शान्ति शान्तिः। अस्तु धन्यवादः पुनः आगामि रविवासरे मिलामः कृपया 10:30 पूर्वम् एकनिमेषं पूर्वं प्रवेशं करोतु। धन्यवादः महोदय। धन्यवादः महोदय। धन्यवादः महोदय। धन्यवादाः। आलस्यं भवति अद्य आलस्यं भवति क्षम्यताम्।